घृतेन आसन्नमः अत्रागत घृतेन आसन्नमः घृतेन आसन्नमः घृतेन घृतेन आसन्नमः घृतेन पादासन्नमः पाद्यो नमः शिरसे अर्घ्यं स्वाहा मुखे पुनराचमनं समर्पयामि। गन्धो नमः पुष्पाणि स्वाहाभूषणे पुरडिरे पुष्पाणि स्वाहाभूषणे धूपं स्वाहा दीपं स्वाहा सर्वलक्षण संपन्नजटामुण्डमण्डितं सुमधुराधरं पीताम्बरं सर्वाभरणं शीतं शीतपद्मासनं सन्तं दारुणद्भूतः चतुष्पदिनासंसो षोडशोत्तरं विराजित सप्तशृङ्गा सप्तजिह्वादिसर्षकं रसनमनिषधाय सर्वकामासिद्धितम् अग्निप्रज्वलितं वन्दे जातवेदहुतासनं हिरण्यवर्णकमलं समिधविश्वद्विशान्तविदुर्गाख्य धीमहि तन्नो वह्निः प्रचोदयात्। ओम प्रजापते स्वाहा इदं प्रजापते ओम इंद्राय स्वाहा इदं इंद्राय ओग्नाय स्वाहा इदं अग्नाय ओम सोमाय स्वाहा इदं सोमाय सोमाय ओम गणनात्वा गणपति भवामहे गणनात्वा गणपति भवामहे निरत्वा प्रियपति भवामहे निरत्वा निधिपति भवामहे सोमम अहमदानि गणपताय स्वाहा इदं गणपतये ओ गणनात्वा गणपति भवामहे निरत्वा प्रियपति भवामहे निरत्वा निधिपति भवामहे सोमम अहमदानि गणपताय स्वाहा इदं गण स्वाहा इदं गणपतये ओ गणनात्वा गणपति भवामहे स्वाहा इदं गणपतये गणनात्वा गणपति भवामहे स्वाहा इदं गणपतये गणनात्वा गणपति भवामहे स्वाहा इदं गणपतये स्वाहा इदं गायत्री दिव्यै भूर्भुवः तस्य भूर्भुवः स्वाहा इदं गायत्री दिव्यै भूर्भुवः तस्य विवरणं स्वाहा इदं गायत्री दिव्यै भूर्भुवः तस्य स्वाहा इदं गायत्री दिव्यै सावित्री रूपे नमः स्वाहा इदं सावित्री दिव्यै पावकानाथ स्वाहा इदं सरस्वती दिव्यै सरस्वती दिव्यै।